ॐ श्री परमात्मने नमः। श्रीमद् भागवते प्रथमस्कन्धे सप्तदशोऽध्यायः। सूत उवाच, तत्र गोमिथुनम् राजा हन्यमानमनाथवत् दण्डहस्तम् च वृषलम् तद्दृशेऽनुपलाञ्छनम् वृषम् मृणालधवलम् हेमे हन्तमिव बिभ्युतम् वेपमानम् पदैकेन सीदन्तम् शूद्रताडितम् गाञ्च धर्मदुघान्दीनाम् वृषम् शूद्रपदाहताम् विवत्साम् साश्रुवदनाम् क्षामाम् यवसमिच्छतीम् पप्रच्छरतमारूढ कार्तस्वर परिच्छदम् मेघगम्भीरया वाचा समारोपित कार्मुकः कस्त्वम् मत्शरणे लोके बलाध्यंस बलान् बलि नरदेवोऽसि वेषेण नटवत्कर्मणा द्विजः यस्त्वम् कृष्णे गते दूरम् सह गाण्डीव धन्वनाम् शोचोऽस्य शोच्यान्रहसि प्रहरन् वधमर्हसि त्वम् वा मृणालधवलः पादैर्न्यून्यः पदाचरन् वृषरूपेण किम् कश्चिद् देवो नः परिखेदयन् न जातु पौरवेन्द्राणाम् दोर्दण्डपरिरम्यते भूतलेऽनुपतन्त्यन्स्मिन् विना ते प्राणिनाम् शुचः मा सौरभये यानुशो शुचो वेतु ते वृषलाभयम् मा रोदिरम्बभद्रन्ते खलानाम् महिषास्तरि यस्य राष्ट्रे प्रजा सर्वा स्रस्यन्ते साध्वसाधुभिः तस्य मत्तस्य नश्यन्ति कीर्तिरायुर्भगो गतिः एष राज्ञाम् परो धर्मो ह्यार्ता नामार्तिनिग्रहः अत एनम् वधिष्यामि भूतद्रुहमसत्तमम् को वृषत्तव पादां स्त्रीन् सौरभेय चतुष्पद मा भूवंस्त्वादृशा राष्ट्रे राज्ञाम् कृष्णानुवर्तिनाम् आख्याहि वृषभद्रम् वः साधूनाम कृतागसाम् आत्मवैरूप्यकर्तारम् पार्थानाम् कीर्तिदूषणम् जनेनागस्य गम् युञ्जन् सर्वतोऽस्य च मद्भयम् साधूनाम् भद्रमेव स्यादसाधुदमने कृते अनागस्विह भूतेषु य आगस्कृन्निरङ्कुशहम् आहर्तास्मि भुजम् साक्षादमर्तस्यापि साङ्गदम् राज्ञो हि परमो धर्म स्वधर्मस्थानुपालनम् शासतोऽन्यान्यथा शास्त्र मनापद्युत्पथानिह धर्म उवाच एतद्वः पाण्डवेयानाम् युक्तमार्ताभयं वचः येषाम् गुणगणैः कृष्णो दौत्यादौ भगवान् कृतः न वयम् क्लेशबीजानि यतस्युः पुरुषर्षभ पुरुषम् तम् विजानीमो वाक्यभेदविमोहिताः केचिद्विकल्पवसना आहुरात्मानमात्मनः दैवमन्ये परे कर्म स्वभावमपरे प्रभुम् अप्रतर्क्यादनिर्देश्यादिति केष्वपि निश्चयः
अत्रानुरूपं राजर्षे विमृश्वस्वमनीषया। सूत उवाच एवं धर्मे प्रवदति स सम्राड्विजसत्तमो समाहितेन मनसा विखेदः पर्यचष्टतम्। राजोवाच धर्मं ब्रवीषि धर्मज्ञ धर्मोऽसि वृषरूपधृक् यद्धर्मकृतस्थानं सूचकस्यापि तद्भवेत्। अथवा देवमायाया नूनं गतिरगोचरा चेतसोऽवचसश्चापि भूतानामिति निश्चयः। तपः शौचं दया सत्यमिति पादाः कृते कृताः। अधर्मांशैश्रयो भग्नाः स्वयसङ्गमदैस्तव। इदानीं धर्मपादस्ते सत्यं निर्वर्तयेद्यतः। तं जिघृक्षत्यधर्मो यमनृते नैधितः कलिः। इयञ्च भूर्भगवता न्यासितोरुभरा सति श्रीमद्भिस्तत्पदन्यासैः सर्वतः कृतकौतुका। शोचत्यश्रुकला साध्वी दुर्भगेवोज्झिताधुनाम् अब्रह्मण्या नृपव्याजा शूद्रा भोक्षन्ति मामिति। इति धर्मं महीं चैव सान्तयित्वा महारथः निशातमाददे खड्गं कलये धर्महेतवे। तं जिघांसुमभिप्रेत्यो विहाय नृपलाञ्छनम् तत्पादमूलं शिरसा समगाद्भयविह्वलः। पतितं पादयो वीर कृपया दीनवत्सलः। शरण्यो नावधीत् शल्योक्य आह चेदं हसन्निव। राजोवाच न ते गुडाके शयशोधराणां बद्धाञ्जलेर्वै भयमस्ति किञ्चित्। न वर्तितव्यं भवता कथञ्चन क्षेत्रे मदीये त्वमधर्मबन्धुः। त्वां वर्तमानं नरदेवदेहेष्वनुप्रवृत्तो यमधर्मपूगः। लोभो नृतं चौर्यमनार्यमौहो ज्येष्ठा च माया कलहश्च दम्भः। न वर्तितव्यं तदधर्मबन्धो धर्मेण सत्येन च वर्तितव्ये। ब्रह्मा वर्ते यत्र यजन्ति यज्ञैर्यज्ञेश्वरं यज्ञवितानविज्ञाः। यस्मिन् हरिर्भगवानिज्यमानो इज्या मूर्तिर्यजतां शन्तनोति। कामानमोघान् सिरजङ्गमानामन्तर्बहिर्वायुरिवैष आत्मा। सूत उवाच परीक्षितैवमारिष्ट सकलैर्जातवे पथुः। तमुद्यतासि माहेदं दण्डपाणिमिवोद्यतम्। कलिरुवाच यत्र क्वचन वस्यामि सार्वभौमत्वदाज्ञया लक्षये तत्र तत्रापि त्वामातेषु शरासनम्। तन्मे धर्मभृतां श्रेष्ठ स्थानं निर्देष्टुमर्हसि। यत्रैव नियतो वत्स्य आतिष्ठंस्तेऽनुशासनम्। सूत उवाच अभ्यर्थितस्तदा तस्मै स्थानानि कलये ददौ। द्यूतं पानं श्रियः सूना यत्राधर्मश्चतुर्विधः। पुनश्च याचमानाय जातरूपमदात् प्रभुः। ततो नृतं मदं कामं रजो वैरं च पञ्चमम्।
अमूनि पञ्चस्थानानि ह्यधर्म प्रभवः कलिः औत्तरेयेण दत्तानि न्यवसत्तन्निदेशकृत् अथैतानि न सेवेत बभूषुः पुरुषः क्वचित् विशेषतो धर्मशीलो राजा लोकपतिर्गुरुः वृषस्य नष्टां स्त्रीन् पादान् तपःशौचं दयामिति प्रतिसन्दधव आश्वास्य महीं च समवर्धयत् स एष एतर्ह्यभ्यास्त आसनं पार्थिवोचितम् पितामहेनोपन्यस्तम् राज्ञारण्यं विवीक्षताम् आस्तेऽधुना स राजर्षिः कौरवेन्द्रश्रियोल्लसन् कजाह्वये महाभागश्चक्रवर्ती बृहत्श्रवाः इत्यम्भूतानुभावोऽयमभिमन्युसुतो नृपः यस्य पालयतः क्षोणीं यूयं सत्राय दीक्षिताः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे कलिनिग्रहो नाम सप्तदशोऽध्यायः श्रीकृष्णार्पणमस्तु हरये नमः हरये नमः हरये नमः।